ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ರೀ ಗಣೇಶಾಯ ನಮಃ. ಶ್ರೀಮಾತ್ರೇ ನಮಃ. ಓಂ ಲಲಂತಿಕಾ ಲಸತ್ಪಾಲಾಯೈ ನಮಃ. ಶ್ರೀಮದ್ದೇವಿ ಭಾಗವತ ಮಹಾಪುರಾಣ ಮೂಲ ಪಾರಾಯಣಂ ಸ್ಕಂದಂ 6 அத்தியாயம் 15 நிமிஷாபம். ಓಂ ನಮಃ ಚಂಡಿಕಾಯೈ ಜನಮೇಜಯ ಉವಾಚ ದೇಹ ಪ್ರಾಪ್ತಿ ವಸಿಷ್ಠಸ್ಯ ಕಥಿತಾ ಭವತಾ ಕಿಲ ನಿಮಿಕ್ಕತಂ ಪುನರ್ದೇಹಂ ಪ್ರಾಪ್ತವಾನಿತಿ ಮೇ ವದ. ವ್ಯಾಸೋವಾಚ ವಸಿಷ್ಠೇನ ಚ ಸಂಪ್ರಾಪ್ತಃ ಪುನರ್ದೇಹೋ ನರಾಧಿಪ ನಿಮಿನಾ ನ ತಥಾ ಪ್ರಾಪ್ತೋ ದೇಹಶಾಪಾದನಂತರಂ ಯಥಾ ಶಬ್ದೋ ವಸಿಷ್ಠೇನ ತದಾ ತೇ ಬ್ರಾಹ್ಮಣಾಕೃತೌ ಋದ್ವಿಜೋ ಯೇ ವೃತಾರಾಜ್ಞಾ ತೇ ಸರ್ವೇ ಸಮಚಿಂತಯನ್ ಕಿಂ ಕರ್ತವ್ಯಮಹೋಸ್ಮಾಭಿಃ ಶಾಪದಗ್ಧೋ ಮಹೀಪತಿಗೆ ಅಸ್ಮಿನ್ ಯಜ್ಞೇ ಸಂಪೂರ್ಣೆ ದೀಕ್ಷಾಯುಕ್ತಶ್ಚ ಧಾರ್ಮಿಕಃ. किं कर्तव्यं कार्यमेताद् विपरीतभूत् किल अवश्यं भावि भावत्वाद शक्तस्म निवारणे मन्त्रैर्बहुविधैर्देहं तदा तस्य महात्मनः रक्षितं धारयामासु किञ्चित् श्वसनं संयुतं गन्धैर्माल्यैश्च विविधैः पूज्यमानं मुहुर्मुहुः मन्त्रशक्त्या प्रतिष्ठभ्य निर्विकारं सुपूजितं समाप्ते च क्रतौ तत्र देवा सर्वे समागताः ऋत्विग्भिस्तुता सर्वे सुप्रीताश्च भवन् नृप विज्ञप्तं मुनिभिस्तोत्रैः निर्विण्णात्मानमब्रुवन् प्रसन्ना स्म महीपाल वरं वरयसो व्रत यज्ञेनानेन राजर्षे वरं जन्म विधीयते देवदेहं नृतेहं वा यत्ते मनसि वाञ्छितम्. दृप्तकामं पुरोदास्ते मृत्युलोके यथा सुखम् एवमुक्तो निमेरात्मा सन्तुष्टस्तानुवाचः न देहे मम वाञ्छास्ति सर्वदैव विनश्वरे वासो मे सर्वसत्त्वानां दृष्टावत् सुरोत्तमाः नेत्रेषु सर्वभूतानां वायुभूतश्चराम्यहम्. एवमुक्तासुरास्तत्र निमेरात्मानमब्रुवन् प्रार्थयत्वं महाराज देवीं सर्वेश्वरीं शिवां मकेनानेन सन्तुष्ट सा ते भीष्टं विदास्यति. स देवैरेव मुक्तस्तु प्रार्थयामास देवतां स्तोत्रैः नानाविधैर्दिव्यैः भक्त्या गतया गिरा प्रसन्ना सा तदा देवी प्रत्यक्षं दर्शनं ददौ कोटिसूर्यप्रतीकाशं रूपं लावण्यदीपितम्. दृष्ट्वा प्रमुदिता सर्वे कृतकृत्याश्च चेतसि प्रसन्नायां देवतायां राजा वव्रे वरं नृप ज्ञानं तद्विमलं देहि येन मोक्षो भवेदपि नेत्रेषु सर्वभूतानां निवासो मे भवेदिति. ततः प्रसन्ना देवेशी प्रोवाच जगदम्बिका ज्ञानं ते विमलं भूयात् प्रारब्धस्यावशेषतः नेत्रेषु सर्वभूतानां निवासोऽपि भविष्यति. निमिषं यान्ति चक्षुंषि त्वत्कृते नैव देहिनां तव वासात् सनिमिषा मानवा पशवस्तथा पतङ्गाश्च भविष्यन्ति पुनश्च निमिषासुराः इति तत्त्वा वरं तस्मै तदा श्रीवरदेवता आमन्त्र्य च मुनीन् सर्वाः तत्रैवान्तर्हिताभवत्. अन्तर्हितायां देव्यां तु मुनयस्तत्र संस्थिताः विचिन्त्य विधिवत् सर्वे निमेर्देहं समाहरन् आरण्यं तत्र संस्थाप्य ममन्दोर्मन्त्रवत्तदा मन्त्रहोमैर्महात्मनः पुत्रहेतोर्निमेरत. अरण्यं मध्यमानायां पुत्रभ्रातुरभूत्तदा सर्वलक्षणसम्पन्नः साक्षान्निमिरिवापरः अरण्यामदनाज्जातः तस्मान्मितिरिति स्मृतः येनायं जनकाज्जातः तेनासौ जनको भवत्. विदेहस्तु निमिर्जातो यस्मात् तस्मात् तदन्वये समुद्भूतास्तु राजानो विदेहा इति कीर्तिताः. एवं निमिषुतो राजा प्रतितो जनको भवत्. नगरी निर्मिता तेन गङ्गातीरे मनोहरा मिथिलेति सुविख्याता गोपुराट्टाल संयुता धनधान्य समायुक्ता हट्टशाला विराजिता. वंशेऽस्मिन् येऽपि राजानस्ते सर्वे जनकास्तथा विख्याता ज्ञानिनः सर्वे विदेह परिकीर्तिताः. एतत्ते कथितं राजनिमेराख्यानमुत्तमं शापाद्यस्य विदेहत्वं विस्तरादुदितं मया. राजोवाच भगवन् भवता प्रोक्तं निमिषापस्य कारणं धृत्वा सन्देह मापन्नं मनोमेतीव संचलं वसिष्ठो ब्राह्मणश्रेष्ठो राज्ञश्चैव पुरोहितः
तत्र पङ्कजयोनेस्तु राज्ञा शप्तः कथं मुनिः कुरुं च ब्राह्मणं ज्ञात्वा निमिना न कृता क्षमा यज्ञकर्म शुभं कृत्वा कथं क्रोधमुपागतः ज्ञात्वा धर्मस्य विज्ञानं कथमिक्ष्वाकुसम्भवः क्रोधस्य वशमापन्नः शब्दवान् ब्राह्मणं गुरुं व्यासोवाच क्षमाति दुर्लभा राजन् प्राणिभिरजितात्मभिः क्षमावान् दुर्लभो लोके सुसमर्थो विशेषतः सर्वसङ्गपरित्यागी मुनिर्भवतु तापसः निद्राक्षुदोर्विजेता च योगाभ्यासे सुनिष्ठितः कामक्रोध तथा लोभोऽहङ्कारः चतुर्थकः दुर्ज्ञेय देहमध्यस्थ रिपवस्तेन सर्वथा न भूतः सर्वसंसारे न चैव वर्तते तु न भविता न पुमान् कच्चिद्यो जयेत रिपुनिममान् न स्वर्गे न च भूलोके ब्रह्मलोके हरे पदे कैलासे नेदृशः कश्चित् यो जयेत रिपुनिमान् मुनयो ब्रह्मपुत्र च तथा नेतापसोत्तमाः तेऽपि गुणत्रयाविद्धाः किं पुनर्मानवा भुवि कपिलसाङ्ख्यवेता च योगाभ्यासरतः शुचिः तेनापि दैवयोगाद्धि प्रतग्धा सकरात्मजाः तस्मात् राजन्नहङ्कारात् सञ्जातं भुवनत्रयं कार्यकारणभावात् तद्वियुक्तं कथं भवेत् ब्रह्मा गुणत्रयविष्टो विष्णु चैवादशङ्करः प्रभवन्ति शरीरेषु तेषां भावा पृथक् पृथक् मानवानां च का वार्ता सत्त्वैकान्तव्यवस्थितौ गुणानां शङ्करो राजन् सर्वत्र समवस्थितः कदाचित् सत्त्ववृद्धिः स्यात् कदाचित् रजसः किल कदाचित् तमसो वृद्धिः समभावः कदाचन निर्गुण परमात्मासौ निर्लेप परमो व्ययः अलक्ष्य सर्वसत्त्वानाम प्रेमेय सनातनः तथैव परमाशक्तिः निर्गुण ब्रह्मसंस्थिता दुर्ज्ञेया चाल्पमदिभिः सर्वभूतव्यस्वस्थितिः परात्मनस्तथा शक्तेः तयोरैक्यं सदैव हि अभिन्नं तत्त्वभूत ज्ञात्वा मुच्यते सर्वदोषतः तज्ज्ञानादेव मोक्षः स्यादिति वेदान्तडिण्डिमः यो वेद स विमुक्तोऽस्मिन् संसारे त्रिगुणात्मके ज्ञानं तु विविधं प्रोक्तं साप्तिकं प्रथमं स्मृतं वेदशास्त्रार्थ विज्ञानात् तद्भवेत् बुद्धियोगतः विकल्पात् तत्र बहवो भवन्ति मतिकल्पिता अनुपवाक्यं द्वितीयं तु ज्ञानं तद्दुर्लभं नृप तत्तदा प्राप्यते तस्य वेदुसङ्गो यदा भवेत् शब्दज्ञानान्न कार्यस्य सिद्धिर्भवति भारत तस्मान्नानुभवज्ञानं सम्भवत्यति मानुषम् अन्तर्गतं तमच्चेतुं शाब्दबोधो हि न क्षमः यथा न नश्यति तमः कृतया दीपवार्तया तत्कर्म यन्न बन्धाय सा विद्याया विमुक्तये आयासाय परं कर्म विद्यान्या शिल्पनैपुण्यं शीलं परहितत्वच्च घोपाभावक्षमा धृतिः सन्तोषश्चेति विद्यायाः परिभागोज्ज्वलं फलं विद्यया तपसा वापि योगाभ्यासेन भूपते विना कामादिशत्रूणां नैव नाशः कदाचन कामक्रोधादयो भावाश्चित्तजा परिकीर्तिताः ते तदा न भवन्त्येव यदा वै निर्जितं मनः तस्मात् निमिना राजन् न क्षमा विहिता मुनौ यथा ययातिना पूर्वं कृता शुक्रे कृता गसी भृगुपुत्रेण सप्तोऽपि ययादिर्नृपसत्तमः न शशाप मुनिं क्रोधाज्जरां राजा गृहीतवान् कश्चित् सौम्यो भवेत् कश्चित् क्रूरो भवति पार्थिवः स्वभावभेदान् नृपते कस्य दोषोऽत्र कल्प्यते हैहया भार्गवान् पूर्वं धनलोभात् पुरोहितान् ब्राह्मणान् मूलतः सर्वां चित्तुदो क्रोधमूर्छिताः पादकं पृष्ठतः कृत्वा ब्रह्महत्यासमुद्भवम् इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्र्यां संहितायां षष्ठस्कन्धे देवी महिम्नि नानाभाववर्णनं नाम पञ्चदशोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।